मित्राणि नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः आस्म। इदानीम् अग्रिमम् अभ्यासं कुर्मः। जानीत, भवन्तः जानन्तु इति एषा सूचना अस्ति। भूतकालं दर्शयितुं लङ् लकारः यथा तथा क्तवतु प्रत्ययान्तं तन्नाम भूतकृदन्तरूपम् अपि प्रयुज्यते। किञ्चित् विवरणं करोमि। अगच्छत्, अपठत्, अलिखत् इत्यादीनि लङ् लकाररूपाणि। गतवान्, पठितवान्, उक्तवान् इत्यादीनि क्तवतु प्रत्ययान्तानि रूपाणि। क्तवतु प्रत्ययान्तानां प्रथमपुरुष उत्तमपुरुषादिभेदाः न भवन्ति, अपि तु पुंस्त्रीनपुंसकभेदाः एव। अतः एतस्य प्रयोगः सरलः भवति। तत्र लकारस्य प्रयोगः चेत् प्रथमपुरुषे अपठत् इति, मध्यमपुरुषे अपठः इति, उत्तमपुरुषे अपठम् इत्येवं रूपभेदः भवति। किन्तु क्तवतु प्रयोगः क्रियते चेत् त्रिषु अपि पुरुषेषु गतवान्, पठितवान् इति एकमेव रूपं पुल्लिङ्गे, स्त्रीलिङ्गे चेत् गतवती, पठितवती इत्येवं रूपभेदः भवति। नपुंसकलिङ्गे चेत् गतवत्, पतितवत् इत्येवं रूपाणि भवन्ति। एतत् मनसि निधाय इदानीम् अग्रिमम् अभ्यासं कुर्मः। तानि क्तवतु प्रत्ययान्तानि रूपाणि कथं भवन्ति इति चेत् यथा पठति, पठितवान्, पठितवती, लिखति, लिखितवान्, लिखितवती, गच्छति, गतवान्, गतवती, धावति, धावितवान्, धावितवती, खादति, खादितवान्, खादितवती, पतति, पतितवान्, पतितवती, करोति, कृतवान्, कृतवती, स्थापयति, स्थापितवान्, स्थापितवती, क्रीडति, क्रीडितवान्, क्रीडितवती, आगच्छति, आगतवान्, आगतवती, क्षालयति, क्षालितवान्, क्षालितवती, पीडयति, पीडितवान्, पीडितवती। यद्यपि अत्र पुल्लिङ्गरूपं स्त्रीलिङ्गरूपञ्च एव दर्शितम् अस्ति, नपुंसकलिङ्गे अपि रूपं भवति। यथा पठितवत्, लिखितवत्, गतवत् इत्यादि रूपाणि भवन्ति। सर्वत्रापि समानानि रूपाणि भवन्ति इति न चिन्तनीयम्। कानिचित् विशिष्टानि रूपाणि अपि भवन्ति। यथा नमति, नतवान्, नतवती, पचति, पक्ववान्, पक्ववती, जानाति, ज्ञातवान्, ज्ञातवती, गायति, गीतवान्, गीतवती, गृह्णाति, गृहीतवान्, गृहीतवती, इच्छति,
इष्टवान् इष्टवती पश्यति दृष्टवान् दृष्टवती तरति तीर्णवान् तीर्णवती पिबति पीतवान् पीतवती नयति नीतवान् नीतवती वसति उषितवान् उषितवती ददाति दत्तवान् दत्तवती तिष्ठति स्थितवान् स्थितवती शृणोति श्रुतवान् श्रुतवती एवं केषाञ्चित् धातूनां रूपाणि किञ्चित् विशिष्टानि भवन्ति अतः विशेष अवधानं करणीयम् उत्तमपुरुषार्थे अपि समानरूपं भवति यथा लट्लकारे गच्छति इति रूपं तस्य लङ्लकारे अगच्छत् इति प्रथमपुरुषे गच्छामि इत्यस्य अगच्छम् इति उत्तमपुरुषे किन्तु द्वयोः अपि स्थाने गतवान् इति एकस्य एव रूपस्य उपयोगः कर्तुं शक्यते भूतकृदन्तस्य प्रयोगः क्रियते चेत् एवमेव पठति इति लट्लकारे अपठत् इति लङ्लकारे पठामि लट्लकारे अपठं लङ्लकारे अनयोः द्वयोः स्थाने पुल्लिङ्गे पठितवान् इति एकमेव रूपम् करोति लङ्लकारे अकरोत् करोमि लङ्लकारे अकरवम् द्वयोरपि स्थाने पुल्लिङ्गे कृतवान् इति रूपम् इच्छति इत्यस्य लङ्लकारे ऐच्छत् इति रूपम् इच्छामि इत्यस्य ऐच्छम् इति रूपम् अनयोः द्वयोः स्थाने अपि इष्टवान् इति एकमेव भूतकृदन्तरूपं पुल्लिङ्गे अतः एव भूतकृदन्तरूपाणां प्रयोगः सरलः इदानीं तद्विषये एकम् अभ्यासं कुर्मः गोपीनाथः ग्रामं गतवान् आसीत् ग्रामे सः किं किं कृतवान् इति अत्र लिखितम् अस्ति गोपीनाथः ग्रामम् अगच्छत् सः तत्र मातुलस्य गृहे अवसत् सः बान्धवैः अमिलत् सर्वैः बालकैः सह अक्रीडत् सः ग्रामपार्श्वे विद्यमानां नदीम् अपश्यत् नद्याः जलम् अपिबत् मित्रैः सह नदीम् अतरत् अनेकविधानि फलानि अखादत् अत्यन्तं सन्तोषेण कालम् अनयत् मासान्ते नगरं प्रत्यागच्छत् अनन्तरं मातुलाय पत्रम् अलिखत् इदानीम् आत्मानं गोपीनाथं मत्वा भवान् ग्रामे किं किं कृतवान् इति वदतु यथा अहं ग्रामम् अगच्छम् अहं तत्र मातुलस्य गृहे अवसम् अहं बान्धवैः अमिलम् सर्वैः बालकैः सह अक्रीडम् अहं ग्रामपार्श्वे विद्यमानां नदीम् अपश्यम् नद्याः जलम् अपिबम् मित्रैः सह नदीम् अतरम् अनेकविधानि फलानि अखादम् अत्यन्तं सन्तोषेण
कालम् अनयम् मासान्ते नगरं प्रत्यागच्छम् अनन्तरं मातुलाय पत्रम् अलिखम्। अत्र सर्वत्र भूतकालार्थे लङ्लकारस्य प्रयोगः कृतः अस्ति। एतस्य स्थाने भूतकृदन्तरूपस्य तन्नाम क्तवतु प्रत्ययान्तस्य प्रयोगः सरलः सुकरः च। यथा अहं ग्रामं गतवान्। अहं तत्र मातुलस्य गृहे उषितवान्। अहं बान्धवैः मिलितवान्। सर्वैः बालकैः सह क्रीडितवान्। अहं ग्रामपार्श्वे विद्यमानां नदीं दृष्टवान्। नद्याः जलं पीतवान्। मित्रैः सह नदीं तीर्णवान्। अनेकविधानि फलानि खादितवान्। अत्यन्तं सन्तोषेण कालं नीतवान्। मासान्ते नगरं प्रत्यागतवान्। अनन्तरं मातुलाय पत्रं लिखितवान्। वयम् इदानीम् एकम् अभ्यासं कुर्मः। रामगोपालः चेन्नैनगरं गत्वा इदानीं प्रत्यागतवान् अस्ति। पित्रा सह सः सम्भाषणं करोति। एतत् सम्भाषणं पठन्तु इति लिखितमस्ति। भवन्तः एतत् सम्भाषणं शृण्वन्तु। भवान् चेन्नैनगरं कदा प्राप्तवान्? बुधवासरे प्रातःकाले 7 अहं प्राप्तवान्। अनन्तरं भवान् किं किं कृतवान्? अहं प्रथमं मित्रस्य गृहं गतवान्। तत्रैव स्नानं कृतवान्। उपाहारमपि स्वीकृतवान्। ततः त्यागराजनगरं गतवान्। भवान् एकः एव गतवान् वा? नैव, मम स्नेहितः मां तत्र नीतवान्। तत्र सभाभवने कार्यक्रमः आयोजितः आसीत्। अहं तत्र मम लेखनं पठितवान्। अनन्तरम् अध्यक्षः मां प्रशंसितवान्। मम योजनाम् अङ्गीकृतवान्। अग्रिमसम्मेलने भागं वोढुं मां प्रार्थितवान्। कार्यक्रमानन्तरं सः एव मां रेल्स्थानकं प्रापितवान्। अत्र भूतकृदन्तस्य तन्नाम क्तवतु प्रत्ययान्तस्य एकवचनरूपाणि पुल्लिङ्गे प्रयुक्तानि सन्ति। एकवचनरूपस्य अन्ते वान् इति भवति। इदानीम् एतद्विषये वयम् एकम् अभ्यासं कुर्मः। उदाहरणं दृष्ट्वा एतेषां लट् लकाररूपाणां क्तवतु प्रत्ययान्तरूपाणि लिखन्तु। यथा गच्छति, गतवान्। पठति, पठितवान्। क्रीडति, क्रीडितवान्। पिबति, पीतवान्। लिखति, लिखितवान्। नयति, नीतवान्। पश्यति, दृष्टवान्। पृच्छति, पृष्टवान्। मिलति, मिलितवान्। त्यजति, त्यक्तवान्। खादति, खादितवान्। जानाति, ज्ञातवान्। प्रेषयति, प्रेषितवान्। प्रक्षालयति,
प्रक्षालितवान् उत्तिष्ठति उत्थितवान् उपविशति उपविष्टवान् स्मरति स्मृतवान् तिष्ठति स्थितवान्। एतावता वयं पुल्लिङ्गे क्तवतु प्रत्ययान्तस्य एकवचनरूपाणि सम्यक् ज्ञातवन्तः स्मः। इदानीं वयं बहुवचनरूपाणां विषये ज्ञानं प्राप्नुमः। तदर्थम् एका कथा अस्ति। एतां कथां पठन्तु। कथायाः नाम अस्ति वृद्धस्य उपदेशः। कश्चन वृद्धः, तस्य 5 पुत्राः, ते सर्वे अलसाः, कार्यमेव न कुर्वन्ति। वृद्धः बहुवारम् उपदेशं कृतवान्, परन्तु ते न श्रुतवन्तः। वृद्धस्य मरणकालः आगतः। तदा सः पुत्रान् उक्तवान्, पुत्राः, मम क्षेत्रे कुत्रापि निधिः अस्ति, भवन्तः क्षेत्रं खनन्तु, तं निधिं प्राप्नुवन्तु इति। वृद्धः दिवङ्गतः। वृद्धस्य मरणानन्तरं पुत्राः क्षेत्रं गतवन्तः। क्षेत्रे सर्वत्र खननं कृतवन्तः, अन्विष्टवन्तः च, परन्तु निधिं न लब्धवन्तः। अनन्तरं ते चिन्तितवन्तः, कथमपि वयं क्षेत्रस्य खननं कृतवन्तः, इदानीं कर्षणं कुर्मः इति। ते क्षेत्रं कृष्टवन्तः, बीजानि उप्तवन्तः। अल्पेन एव कालेन सस्यानि प्रवृद्धानि। कालान्तरे ते अधिकं धान्यं प्राप्तवन्तः। तत् ते विक्रीतवन्तः, बहुधनं सम्पादितवन्तः च। तदा ते पितुः वचनं स्मृतवन्तः। तस्य अभिप्रायः कः आसीत् इति ज्ञातवन्तः च। भूतकृदन्तस्य पुल्लिङ्गे बहुवचनरूपाणि अत्र प्रयुक्तानि सन्ति। बहुवचनरूपस्य अन्ते वन्तः इति भवति। इदानीं वयम् एतद्विषये एकम् अभ्यासं कुर्मः। उदाहरणं दृष्ट्वा एतेषां बहुवचनरूपाणि लिखन्तु। यथा गतवान्, गतवन्तः, पठितवान्, पठितवन्तः, पतितवान्, पतितवन्तः, क्रीडितवान्, क्रीडितवन्तः, उक्तवान्, उक्तवन्तः, पीतवान्, पीतवन्तः, लिखितवान्, लिखितवन्तः, नीतवान्, नीतवन्तः, दृष्टवान्, दृष्टवन्तः, पृष्टवान्, पृष्टवन्तः, मिलितवान्, मिलितवन्तः, त्यक्तवान्, त्यक्तवन्तः, खादितवान्, खादितवन्तः, ज्ञातवान्, ज्ञातवन्तः, कृतवान्, कृतवन्तः, श्रुतवान्, श्रुतवन्तः, दत्तवान्, दत्तवन्तः, प्रेषितवान्, प्रेषितवन्तः, उत्थितवान्, उत्थितवन्तः, उपविष्टवान्। उपविष्टवन्तः। एतद्विषये वयम् इदानीम् अग्रिमम् अभ्यासं कुर्मः। एतेषां वाक्यानां
वचनपरिवर्तनं कुर्वन्तु। एकवचनतः बहुवचनं प्रति परिवर्तनं करणीयं। यथा शिक्षकः छात्रं पाठितवान्। शिक्षकाः छात्रं पाठितवन्तः। शिक्षकः गृहपाठं लिखितवान्। शिक्षकाः गृहपाठं लिखितवन्तः। पंडितः ग्रन्थं परिशीलितवान्। पण्डिताः ग्रन्थं परिशीलितवन्तः। एषः बान्धवान् आमन्त्रितवान्। एते बान्धवान् आमन्त्रितवन्तः। सः पत्रं प्रेषितवान्। ते पत्रं प्रेषितवन्तः। भवान् संस्कृतं ज्ञातवान्। भवन्तः संस्कृतं ज्ञातवन्तः। नटः जनानां मनः आकृष्टवान्। नटाः जनानां मनः आकृष्टवन्तः। वानरः फलं खादितवान्। वानराः फलं खादितवन्तः। अहं विषयं स्मृतवान्। वयं विषयं स्मृतवन्तः। प्रवाचकः वार्तां पठितवान्। प्रवाचकाः वार्तां पठितवन्तः। चित्रकारः चित्रं दर्शितवान्। चित्रकाराः चित्रं दर्शितवन्तः। भूतकाले क्तवतु प्रत्ययान्तस्य एकवचनरूपस्य बहुवचनरूपस्य च सम्यक् अभ्यासं वयं कृतवन्तः। वयम् अग्रिमे पाठे पुनः मेलिष्यामः। नमो नमः।